चतुर्दशोऽध्यायः। ब्रह्मोवाच। नौमीड्यते भृगपुषे तडिदम्बराय गुञ्जावतंसपरिपिच्छलसन्मुखाय वन्यस्रजे कवलवेत्रविषाणवेणु लक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय। अस्यापि देववपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेशे महित्ववसितुं मनसान्तरेण साक्षात् तवैव किमुतात्मसुखानुभूतेः। ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति सन्मुखरितां धवदीयवार्तां स्थाने स्थिता श्रुतिगतां तनुवाङ्मनोभिर्ये प्रायशो जितजितोऽप्यसि तैस्त्रिलोक्याम्। श्रेयः श्रुतिं भक्तिमुदस्यते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशल एव शिष्यते नान्यद्यथा स्थूलतुषावघातिनाम्। पुरे अभूमन् बहवोऽपि योगिनस्त्वदर्पितेहा निजकर्म लब्धया विबुध्य भक्त्यैव कथोपनीतया प्रपेदिरेञ्जोच्युते गतिं परां। तथापि भूमन् महिमा गुणस्य ते विबोद्धुमर्हत्यमलान्तरात्मभिः अविक्रियात् स्वानुभवादरूपतो यनन्यबोध्यात्मतया न चान्यथा। गुणात्मनस्तेऽपि गुणान् विमातुं हितावतीर्णस्य कैशिरेस्य कालेन यैर्वा विमितासु कल्पैर्भूपान् सवख्ये मिहिकाद्युभासः। तत्तेऽनुकम्पां सुसमीक्षमाणो भुञ्जान एवात्मकृतं विपाकं हृद्वाग्वपुर्भिर्विदधन्नमस्ते जीवेत यो मुक्तिपदे सदाय भाक्। पश्येष मे नार्यमनन्ताद्ये परात्मनि त्वय्यपि मायि मायिनी मायां वितत्ते क्षितुमात्मवैभवं ययं कियानैच्छमिवार्चिरग्नौ। अतः क्षमस्वाच्युत मे रजो भुवो यजानत त्वत्पृथगीशमानिनः अजावलेपान्ततमोऽन्तचक्षुष एषोऽनुकम्प्यो मयि नाथवानिति। क्वाहं तमो महदहं खचराग्निवार्भूसंवेष्टिताण्डघटसप्तवितस्थिकायः क्वेदृग्विधा विगणिताण्डपराणुचर्या वाताध्वरोमं विवरस्य च ते महित्वम्। उत्क्षेपणं गर्भगतस्य पादयो किं कल्पते मातुरधोक्षजागसे किमस्ति नास्ति व्यपदेशभूषितं तवास्ति कुक्षे कियदप्यनन्तः। जगत्त्रयान्तो दधि सम्प्लवोदे नारायणस्योदरनाभिनालात् विनिर्गतो जस्फितिवाङ्न वै मृषा किं त्वीश्वरत्वं न विनिर्गतोऽस्मि। नारायणस्त्वं न हि सर्वदेहिनामात्मास्य धीशाखिललोकसाक्षी नारायणोऽङ्गं नरभूजलाय नात्तच्चापि सत्यं न तवैव माया। तच्चेज्जलस्थं तव सज्जगद्वपुः किं मे न दृष्टं भगवंस्तदैव किं वा सुदृष्टं हृदि मे तदैव किं नो सपद्येव पुनर्व्यदर्शि। अत्रैव माया धमनावतारे यस्य प्रपञ्चस्य बहिस्फुटस्य कृत्स्नस्य चान्तर्जठरे जनन्या माया त्वमेव प्रकटीकृतं ते। यस्य कुक्षाविदं सर्वं सात्मं भाति यथा तथा तत्त्वय्यपि तत्सर्वं किमिदं मायया विना। अद्यैव त्वदृतेस्य किं मम न ते माया त्वमादर्शिता मे कोऽसि प्रथमं ततो व्रजसुहृत् वत्सा समस्तापि तावन्तोऽसि चतुर्भुजा सदखिलैः साकं मयोपासितास्तावन्त्येव जगन्त्यभूस्तदमितं ब्रह्माद्वयं शिष्यते। अजानतां त्वत्पदवीमनात्मन्यात्मात्मना भासि वितत्य मायां सृष्टा विवाहं जगतो विधान इव त्वमेषोऽन्त इव त्रिनेत्रः। सुरेष्विशिष्वीश तथैव नृष्वपि तिर्यक्षु यादस्वपि ते जनस्य जन्मासतां दुर्मदनिग्रहाय प्रभो विधाता सदनुग्रहाय च। को वेत्ति भूमन् भगवन् परात्मन् योगेश्वरोतीर्भवतस्त्रिलोक्यां क्व वा कथं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायाम्। तस्मादिदं जगदशेषमसत्स्वरूपं स्वप्नाभमस्तधिषणं पुरुदुःखदुःखं त्वय्येव नित्यसुखबोधतनावनन्ते मायात उद्यदपि यत्सदिवावभाति। एकस्त्वमात्मा पुरुषः पुराणः सत्यस्वयं ज्योतिरनन्ताद्यः नित्योऽक्षरोजस्रसुखो निरञ्जनः पूर्णोद्वयो मुक्त उपाधितो मृतः। एवं विधं त्वां सकलात्मनामपि स्वात्मानमात्मात्मतया विचक्षते। गुरुवर्कलब्धोपनिषत्सु चक्षुषा ये ते तरन्तीव भवान् ऋताम्बुधिम्। आत्मानमेवात्मतया विजानतां तेनैव जातं निखिलं प्रपञ्चितं। ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्ज्वामहेर्भोगभवा भवौ यथा। अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौ स्तरितज्ञभावात्। अजस्रचित्यात्मनि केवले परे विचार्यमाणे तरणाविवाहनि। त्वामात्मानं परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मृग्य अहोग्यजनताज्ञता। अन्तर्भवेनन्तभवन्तमेव यतत्यजन्तो मृगयन्ति सन्तः। असन्तमप्यन्त्यहिमन्तरेण सन्तं गुणं तं किमुयन्ति सन्तः। अथापि ते देवपदाम्बुजद्वय प्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्य एकोऽपि चिरं विचिन्वन्। तदस्तु मे नाथ स भूरिभागो भवेत्र वान्यत्र तु वा तिरश्चां येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम्। अहोति धन्या व्रजगोरमण्यः स्तन्यामृतं पीतमतीव ते मुदा यासां विभो वत्सतरात्मजात्मना यतृप्तयेद्यापि न चालमध्वराः। अहो भाग्यमहो भाग्यं नन्दगोपव्रजौकसां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनम्। एषां तु भाग्यमहिमाच्युततावदास्तामेकादशैव हि वयं बत भूरिभागाः। एतदृशीकचषकैरसकृत्पिबामः सर्वादयोऽङ्ग्युदजमध्वमृतासवं ते। तद्भूरिभाग्यमिह जन्म किमप्यटव्यां यद्गोकुलेऽपि कतमाङ्घ्रिरजोऽभिषेकं। यज्जीवितं तु निखिलं भगवान् मुकुन्दस्त्वद्यापि यत्पदरजश्रुतिमृग्यमेव। एषां घोषनिवासिनामुत भवान् किं देवरातेति नश्चेतो विश्वफलात् फलं त्वदपरं कुत्राप्ययन्मुह्यति। सद्वेषादिव पूतनापि सकुला त्वामेव देवा पिता यद्धामार्थसुहृत्प्रियात्मतनय प्राणाशयास्त्वत्कृते। तावद्रागादयस्तेनास्तावत्कारागृहं गृहं तावन्मोहं गृणिगडो यावत् कृष्णनते जनाः। प्रपञ्चं निष्प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्नजनतानन्दसन्दोहं प्रथितुं प्रभो। जानन्त एव जानन्तु किं बहुक्त्या न मे प्रभो मनसो वपुषो वाचो वैभवं तव गोचरः। अनुजानीहि मां कृष्ण सर्वं त्वं वेत्सि सर्वदृक् त्वमेव जगतां नाथो जगदेतत्तवार्पितम्। श्रीकृष्णवृष्णिकुलपुष्करजोषदायिन् क्ष्मानिर्जरद्विजपशूदधिवृद्धिकारिन् उद्धर्मशार्वरहरक्षितिराक्षसद्रुगाकल्पमार्कमर्हन् भगवन् नमस्ते। श्रीशुक उवाच इत्यभिष्टूय भूमानं त्रिपरिक्रम्य पादयोः नत्वाभीष्टं जगद्धाता स्वधाम प्रत्यपद्यत। ततोऽनुज्ञाप्य भगवान् स्वभुवं प्रागवस्थितान् वत्सान् पुलिनमानिन्ये यथा पूर्वसखं स्वकम्। एकस्मिन्नपि यातेऽब्दे प्राणेशं चान्तरात्मनः कृष्णमाया हता राजन् क्षणार्धं मे निरेर्भकाः। किं किं न विस्मरन्तीह मायामोहितचेतसः यन्मोहितं जगत्सर्वमभीक्ष्णं विस्मृतात्मकम्। ऊचुश्च सुहृतः कृष्णं स्वागतं ते तिरंहसा नैकोऽप्यभोजिकवल एहीतः साधु भुज्यताम्। ततो हसन् ऋषिकेशोऽभ्यवृत्य सहार्भकैः दर्शयंश्चर्माजगरं न्यवर्तत वनाद्व्रजम्। बर्हप्रसूननवधातु विचित्रिताङ्गः प्रोद्दामवेणुदलशृङ्गरवोत्सवाढ्यः वत्सान् गृह्णन्ननुगगीतपवित्रकीर्तिर्गोपीदृगुत्सवदृशिः प्रविवेशगोष्ठम्। अज्ञानेन महाव्यालो यशोदानन्दसूनुना हतो विता वयं चास्मदिति बाला व्रजे जगुः। राजोवाच ब्रह्मन् परोद्भवे कृष्णे यान् प्रेमा कथं भवेत् यो भूतपूर्वस्तोकेषु स्वोद्भवेष्वपि कथ्यताम्। श्रीशुक उवाच सर्वेषामपि भूतानां नृपस्वात्मैव वल्लभः इतरे पत्यवित्ताद्यास्तद्वल्लभतयैव हि। तद्राजेन्द्र यथा स्नेहः स्वस्वकात्मनि देहिनां न तथा ममतालम्बे पुत्रवित्तगृहादिषु। देहात्मवादिनां पुंसामपि राजन्यसत्तम यथा देह प्रियतम तथा नयनु ये च तम्। देहोऽपि ममता भाक् चेत्तर्यसौ नात्मवत्प्रियः। यज्जीर्यत्यपि देहेऽस्मिन् जीविताशा बलीयसी। तस्मात् प्रियतमस्वात्मा सर्वेषामपि देहिनां तदर्थमेव सकलं जगदेतच्चराचरं। कृष्णमेनमवेहि त्वमात्मानमखिलात्मनां जगद्धिताय सोऽप्यत्र देहि वा भाति मायया। वस्तुतो जानतामत्र कृष्णं थाष्णु चरिष्णु च भगवद्रूपमखिलं नान्यद्वस्त्विह किञ्चन। सर्वेषामपि वस्तूनां भावार्थो भवति स्थितः तस्यापि भगवान् कृष्णः किं तद्वस्तुरूप्यताम्। समाश्रिता ये पदपल्लवप्लवं महत्पदं पुण्ययशो मुरारेः भवाम्बुधिर्वत्सपदं परं पदं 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 यद्विपदां न तेषाम्। एतत्ते सर्वमाख्यातं यत्पृष्टोऽहमिह त्वया यत्कौमारे हरिकृतं पौगण्डे परिकीर्तितम्। एतत्सुहृद्भिश्चरितं मुरारे रघार्दनं साद्वलजेमनं च व्यक्तेतरद्रूपमजोर्वभिष्टवं शृण्वन् गृह्णन्नेति नरोऽखिलार्थान्। एवं विहारैः कौमारैः कौमारं जहतुर्व्रजे निलायनैः सेतुबन्धैर्मर्कटोत्प्लवनादिभिः। एवं विहारैः कौमारैः कौमारं जहतुर्व्रजे निलायनैः सेतुबन्धैर्मर्कटोत्प्लवनादिभिः। ॐ स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे ब्रह्मस्तुतिर्नाम चतुर्दशोऽध्यायः। श्रीकृष्णार्पणमस्तु। नमोऽस्तु ते महायोगिन् प्रपन्नमनुषाधिमां यथा त्वच्चरणाम्भोजे रतिः स्यादनपायिनी। नमोऽस्तु ते महायोगिन् प्रपन्नमनुषाधिमां यथा त्वच्चरणाम्भोजे रतिः स्यादनपायिनी। बोलिए श्रीमद्भागवत महापुराण की।